వేదమయీం నాదమయీం ఇందుమయీం పరపదోద్యదిందుమయీం మంత్రమయీం తంత్రమయీం ప్రకృతిమయీం నౌమి విశ్వవికృతిమయీం. సంస్కృత భారతీ ఆంధ్రప్రదేశ్ విభాగపక్షతః సంచాల్యమానాయాం अस्यां व्याख्यानमालायां अस्मिन् दिने श्रीहर्ष कृत नैषधीयचरितम् आलक्ष्य किञ्चिदिव संस्कृतानुरागिणां पुरतः उपस्थापयितुम् इच्छामि. संस्कृतसाहित्ये बहवः महाकवयः तत्प्रणीतानि महाकाव्यान्यपि बहूनि सन्ति. महाकविर्नाम कः? शब्दार्थोक्तिषु यः पश्येत् इह किञ्चन नूतनम् उल्लिखेत् किञ्चन प्राच्यं मन्यतां स महाकविः इति काव्यमीमांसायां राजशेखरः वदति. शब्दार्थोक्तिषु यः नूतनं किञ्चन पश्येत् किञ्चन प्राच्यम् उल्लिखेत् सः महाकविः मन्यताम् इति. अस्तु, तादृशाः महाकवयः बहवः सन्ति. तत्प्रणीतानि महाकाव्यान्यपि बहूनि सन्ति. परं पञ्चानां महाकाव्यानाम् आसेतु सीतनगं पठनपाठनादिना महान् प्रसिद्धिः वर्तते इति संस्कृतज्ञाः सर्वे जानन्ति. तन्महाकाव्यप्रणेतॄणां विशिष्टगुणाः अपि सर्वैः कीर्त्यन्ते. यथा उपमा कालिदासस्य भारवेः अर्थगौरवं, दण्डिनः पदलालित्यं, माघे सन्ति त्रयो गुणाः, नवसर्गे गते माघे नवशब्दो न विद्यते, माघे मेघे गतं वयः इत्यादिना. परम् अन्ततो गत्वा उदिते नैषधे काव्ये क्व माघः क्व च भारविः नैषधं विद्वदौषधम् इत्यादि वचनजातं महाकवेः श्रीहर्षस्य नैषधीयचरितं पञ्चमहाकाव्येष्वितरं महाकाव्यचतुष्टयम् अतिशेते इति स्पष्टीकरोति. अर्थात् पञ्चमहाकाव्येषु महाकविषु अग्रेगण्यस्य श्रीहर्षस्य नैषधीयचरितं यद्वर्तते महाकाव्यं तत् सर्वातिशायि महाकाव्यम् इति अस्माभिः ज्ञातुम् एतद् वचनजातम् अस्माकं तत्र ज्ञातुम् अस्मान् मार्गदर्शनं करोति. पुण्यश्लोकस्य चरितम् उदाहरणमर्हति इति विद्यानाथः प्रतापरुद्रीये उक्तवान्. तदुक्तरीत्या महाकविः श्रीहर्षः पुण्यश्लोको नलो राजा, पुण्यश्लोको युधिष्ठिरः, पुण्यश्लोका च वैदेही, पुण्यश्लोको जनार्दनः इति संकीर्त्यमान पुण्यश्लोकेषु आदिमं नलमेव स्वप्रबन्धस्य उदाहरणं कृतवान्, उदाहरणरूपेण गृहीतवान्. पुण्यश्लोकः इत्युक्ते सर्वदा तस्य कीर्तनेन सर्वदा वा अथवा प्रातस्मरणेन वा अस्माकं पुण्यं भवति. तन्नामस्मरणेन तन्नामकीर्तनेन अस्माकं यथा भगवतः नामकीर्तनेन अस्माकं भगवन्नाम संकीर्तनेन पुण्यं भवति, तथा अस्य नलस्य अथवा युधिष्ठिरस्य एतादृशानां महापुरुषाणां नामकीर्तनात् नामस्मरणात् अस्माकं पुण्यं भवति. अतः तादृशस्य नलस्य चरितम् अनेन स्वीकृत्य नैषधीयचरितं निर्मितं वर्तते. कुतः एतद् गृहीतम् अनेन? स्वयं कल्पितं वा न. यदिह अस्ति तदन्यत्र यन्नेह अस्ति न तत् क्वचित् इति प्रसिद्धिङ्गतात् महाभारतात् अयं श्रीहर्षः नलकथां नलदमयन्त्योः विवाहानन्तरं तयोः सरसविहारपर्यन्तां सङ्गृह्य स्वप्रतिभातिशयेन विस्तृतां 22 सर्गपरिमितां महतीं कृतिम् अकरोत्. तत्र नलस्य
दमयन्त्याः च परस्पर अनुरागः, तेषां गुणकीर्तनं, तयोः गुणकीर्तनम्, अनन्तरं तयोः उद्वाहः, विवाह अनन्तरं तयोः विहारादिकं तावत्पर्यन्तमेव अनेन विस्तृतं महाकाव्यं लिखितमस्ति। केवलं तावदेव, समग्रं नैषधस्य चरितं नास्ति। नलदम्पत्योर्मध्ये अनुरागः, विवाहः, तदनन्तरं तेषां विहारः, तावत्पर्यन्तं नलकथा। तत्र 22 सर्गपरिमितं महाकाव्यं तेन प्रणीतमस्ति। तत्र बहुभिः साहित्यशास्त्र इतिहासकारैः श्रीहर्षविषये बहु लिखितं। तत् अस्माभिः द्रष्टुं शक्यते, ग्रन्थेषु अस्माभिः पठितुं शक्यते। स्वयम् अयं महाकविः स्वकीयं वृत्तं स्वग्रन्थेषु सूचितवान्। तदाधारीकृत्य सः कीदृशः, तस्य स्थितिः कीदृशी इति वयं किञ्चित् ज्ञातुं प्रभवामः। श्रीहर्षं कविराजराजिमकुटालङ्कारहीरस्सुतं श्रीहीरस्सुषुवे जितेन्द्रियचयं मामल्लदेवीचयम् इति अस्य नैषधे प्रतिसर्गान्तेषु श्लोकेषु वर्तते। प्रतिसर्गान्तेषु श्लोकेषु तत्र श्लोकं यद्वर्तते तत्र तत्र पादद्वयं, प्रथमपादः द्वितीयपादश्च। श्रीहर्षः कः? श्रीहीरस्य सुतः। श्रीहीरः कः? कविराजराजिमकुटालङ्कारहीरः। हीरः इत्युक्ते मौक्तिकं खलु। मुकुटालङ्कारहीरः सः। सोऽपि महान् कविः आसीत्। तादृशस्य श्रीहीरस्य महान् विद्वान् सः। तस्य अयं सुतः। अयं कीदृशः? जितेन्द्रियचयः। जितेन्द्रियः तत्र अनेन सर्वदा आत्मसाक्षात्कारः अनुभूयते स्म। जितेन्द्रियः अयम्। अस्य माता मामल्लदेवी। मामल्ल इति तमिळपदम् इति परमाचार्याः काञ्चीश्रीचरणाः वदन्ति। अतः मामल्लपुरम् इति तत्र तमिळ्नाडुराज्ये वर्तते। प्रायः एषा द्राविडी स्यात्। सः तस्य पिता तु औत्तराहः, माता तु दाक्षिणात्या, एवं भवेत्। तथा अस्माभिः तद्विषये अपि विचारयितुं शक्यते। एवं तेषु दिनेषु औत्तराः दाक्षिणात्ययोर्मध्ये सम्बन्धः आसीदिति अस्माभिः ज्ञातुं शक्यते। तदस्तु। एवं सर्वदा सः पितृभक्तः वर्तते। मातृनाम पितृनाम सर्वदा गृह्णाति। सः वदति तस्य ग्रन्थविषये, कः तस्य ग्रन्थं, तस्य काव्यम् अवगन्तुं पारयति तद्विषये सः वदति, चमत्काररूपेण वदति। यथा यूनः तद्वत् परमरमणीयापि रमणी कुमाराणाम् अन्तःकरणहरणं नैव कुरुते। परमरमणीयापि रमणी यूनः अन्तःकरणहरणं यथा कुरुते तथा कुमाराणां बालानाम् अल्पवयसाम् अन्तःकरणहरणं नैव कुरुते। तथा मदुक्तिश्चेत् अन्तर्मदयति सुधीभूय सुधियः। सुधीभूय मदुक्तिः अन्तः मदयति। किमस्या नाम स्यात् अरसपुरुषानदरभरैः। तत्र अरसिकाः ये भवन्ति तेषां यदि अरसपुरुषानादरभरैः, तत्र ये रसिकाः न भवन्ति तेषां समूहः तत्र महान् भवतु नाम तैः यदि आक्षिप्यते, अनवगत्य किमपि उच्यते चेत् किन्नश्चिन्नं। सुधियः सुधीभूय अन्तर्मदयति मदुक्तिः इत्युक्ते मम ग्रन्थं ज्ञातुं तत्र नैपुण्यम् अपेक्षते, योग्यता अपेक्षते इति सः वदति। अन्यच्च दिशि दिशि गिरिग्रावाणः स्वां वमन्तु सरस्वतीं
तुलयतु मिधस्तामापात स्फुरध्वनिडम्बरां सपरमपरक्षीरोदन्वान्यदीयमुदीयते मधितुरमृतं खेदच्छेदि प्रमोदनमोदनम्। क्षीरसमुद्रतुल्यः श्रीहर्षकविः अपरो नास्ति, किन्तु एक एव वर्तते। अन्ये कवयः पर्वतशिलासदृशाः। यथा क्षीरसागरः नीरार्थिनः अपि तीरमात्रस्थान् क्षीरेण तर्पयति, लक्ष्मीकौस्तुभामृतादिभिः कृतार्थयति, तथा मदीयकाव्यविचारकस्यैव खेदच्छेदि प्रमोदनं वचनामृतम् उत्पद्यते। न अन्यकाव्यविचारकस्य अन्ये ग्रावतुल्याः नाम पाषाणतुल्याः, अहं क्षीरसमुद्रतुल्यः इति सः स्वयं प्रकटयति, तस्य स्थितिं प्रकटयति। तर्हि कथं ज्ञातुं शक्यते? भवान् तु तादृशः, भवतः ग्रन्थम् अवगन्तुं कथं शक्यते? ग्रन्थग्रन्थिरिह क्वचिदपि न्यासि प्रयत्नान् मया प्रयत्नात् क्वचित् इह अस्मिन् ग्रन्थे ग्रन्थग्रन्थिः न्यासी स्थापिता। प्राज्ञं मन्यमनाः हठेन पठितीमस्मिन् खलः खेलतु। अहं बुद्धिमान् इति मत्वा हठात् कोऽपि अस्मिन् ग्रन्थे मा खेलतु। सः खलः मा खेलतु। खलः नाम दुष्टः। तर्हि कथं? श्रद्धाराद्धगुरुः श्लथीकृतदृढग्रन्थिः समासादयत्वेतत् काव्यरसोर्मिमज्जनसुखव्यासज्जनं सज्जनः। गुरुं श्रद्धया आराध्य श्लथीकृतदृढग्रन्थिः समासादयतु। एतत् काव्यरसोर्मिमज्जनसुखव्यासज्जनं सज्जनः प्राप्नोतु इति वदति। नाम गुरुपरंपरा प्राप्त ज्ञानवान् श्रद्धया गुरुम् आराध्य गुरुमुखात् सर्वं पठित्वा अध्ययनं कृत्वा सम्यक् अवगन्तुं पारयति। अन्यथा स्वयं हठात् किमपि पठ्यते चेत् न किमपि ज्ञातुं शक्नोति इति स्पष्टं वदति। न केवलम् एतत्, अन्यच्च वदति सः कीदृशः? साहित्ये सुकुमारवस्तुनि साहित्ये दृढन्यायग्रहग्रन्थिले तर्के तर्कः कीदृशः? दृढन्यायग्रहग्रन्थिलः। मयि संविधातरि समं लीलायते भारती। साहित्ये तर्के च भारती लीलायते, समं लीलायते मयि संविधातरि। नाम सः तार्किकं तर्कविषयमपि तथैव लिखितुं शक्नोति, अस्माकं कृते प्रदातुं शक्नोति, तथा साहित्यविषयमपि तथा प्रदातुं शक्नोति। नाम समं तस्य भारती समं लीलायते तस्य ग्रन्थे, तस्य ग्रथने। शय्यावास्तु मृदूत्तरच्छदवती, सः उदाहरणं ददाति। शय्यावास्तु मृदूत्तरच्छदवती दर्भाङ्कुरैरास्तृता भूमिर्वा हृदयङ्गमो यदि पतिः तुल्यारतिर्योषितां। योषितां पतिः यदि हृदयङ्गमः भवति तर्हि तेन सह शय्या मृदूत्तरच्छदवती शय्या वा भवतु, दर्भाङ्कुरैः आस्तृता भूमिर्वा भवतु, रतिः तुल्या भवति योषितां यदि पतिः हृदयङ्गमः भवति। तथा अहं समानं वैदुष्यं वहामि साहित्ये तर्के च, अतः समं लीलायते भारती मयि इति सः स्वस्य विषये आत्मनैर्भर्यं प्रकटयति। एवं सः महान् भवति। न केवलं सः अन्यत् तस्य विषये स्वयम् एवं वदति। ताम्बूलद्वयमासनञ्च लभते यः कान्यकुब्जेश्वरात्। कान्यकुब्जेश्वरः इत्युक्ते काशीनरेशः। तदानीं तत्र काशीराजा यः भवति सः कान्यकुब्जस्य कनौज् इति प्रान्तस्य प्रदेशस्यापि राजा आसीत् इति तत्र अस्माभिः ज्ञातुं शक्यते।
अन्येषां विदुषां सः एकं ताम्बूलं ददाति, परं श्रीहर्षस्य ताम्बूलद्वयं, नाम तत्र विशेषगौरवम् अनेन प्राप्तं तत्र कान्यकुब्जेश्वरात्। आसनं च विद्वत् तत्र विदुषां यत् गौरवदायकम् आसनं भवति तादृशम् आसनं च अनेन कान्यकुब्जेश्वरात् प्राप्तं। यत् साक्षात् कुरुते समाधिषु परं ब्रह्म प्रमोदार्णवं। प्रमोदार्णवं प्रमोदसमुद्रं, प्रमोदसमुद्रः यदस्ति परं ब्रह्म समाधिषु यः साक्षात् कुरुते, नाम एषः ब्रह्मसाक्षात्कारवान्, ब्रह्मवित् ब्रह्मैव भवति इति तादृशः परं ब्रह्म निरन्तरं परब्रह्मानुसन्धानेन सर्वदा अवतिष्ठते। यत्काव्यं मधुवर्षी, यस्य काव्यं मधुवर्षी, दर्शितपराः तर्केषु यस्योक्तयः, अनेन प्रयुक्ताः तत्र तर्काः सन्ति, तेषु यस्य उक्तयः, यस्य श्रीहर्षस्य उक्तयः दर्शितपराः, परान् दर्शितान् अकुर्वन्। श्रीहर्षकवेः कृतिः कृतिमृदे तस्याभ्युदीयादियं। सा तादृशी कृतिः श्रीहर्षस्य इति सः स्वयं तत्र स्वकीयं परिचयं करोति। एतावता अस्माभिः किं ज्ञातं, श्रीहर्षः अन्यमहाकविसदृशः नास्ति। अयं तु भिन्नः वर्तते। अयं सर्वशास्त्रविद्वान्, साक्षात्कृतधर्मा, निरन्तरं ब्रह्मानुभूति सहितः, अन्यच्च तत्र तस्य तर्के यादृशी प्रज्ञा वर्तते, साहित्येपि तादृशी प्रज्ञा वर्तते, तादृशः महान् वर्तते श्रीहर्षः इति। न केवलं तत्, अनेन तत्र प्रतिसर्गान्तश्लोकेषु एवं तत्र स्वग्रन्थान् अन्य तत् स्वप्रणीत अन्यग्रन्थनामान्यपि तत्र दत्तानि सन्ति। इदानीं केवलं तस्य ग्रन्थद्वयम् अस्माभिः लभ्यते, न अन्यद् ग्रन्थं न लभ्यते। केवलं ग्रन्थद्वयं खण्डनखण्डकाद्यम् इति शास्त्रग्रन्थम्, अद्वैतशास्त्रग्रन्थं वर्तते, वादग्रन्थः सः लभ्यते। तथा नैषधीयचरितं महाकाव्यं लभ्यते। एतद्वयमेव लभ्यते। पूर्वं नैषधं लिखितं वा, पूर्वं खण्डनखण्डकाद्यं लिखितं वा इत्यत्र खण्डनखण्डतोऽपि सहजात् क्षोदक्षमेतन् महाकाव्येयं व्यगलन्नलस्य चरिते इति षष्ठसर्गस्य अन्ते अनेन खण्डनखण्डतोऽपि सहजात् इति लिखितम्। अतः खण्डनखण्डकाद्य अनन्तरम् एतत् प्रणीतम् इति अस्माभिः अनेन ज्ञायते। खण्डनखण्डकाद्ये तत्र नैषधे युष्माभिः द्रष्टव्यं, तत्र पुरुषोत्तमप्रस्तावे इति तत्रापि उट्टङ्कितमस्ति। अतः समकाले खण्डनखण्डकाद्य नैषधकमहाकाव्यप्रणयनं जातं वा, सः सर्वज्ञः वर्तते। सर्वं कर्तुं समकाले सर्वं, प्रातःकाले खण्डनखण्डकाद्यं विरचितं स्यात्, सायङ्काले अथवा मध्याह्ने भोजनानन्तरं काव्यं रचितं स्यात्, न ज्ञायते अस्माभिः। सः तादृशः प्रतिभावान् इति अस्माभिः ज्ञातुं शक्यते। अन्यच्च स्वकीयं महाकाव्यं तेन एवं प्रशंसितं, कविकुलाद् दृष्ट्वाध्वपान्धे महाकविसमूहेन अदृष्टवो अध्वा प्रमेयमार्गः तस्य पान्थे नित्यं पथिके। महाकविसमूहेन अदृष्टः अध्वा मया दृष्टः, मया इदानीं प्रदर्श्यते इति नैषधकाव्ये तेन उक्तं। न केवलं तत्, तर्केष्वपि असमश्रमस्य, न केवलमहं साहित्ये तर्केषु, न एकः तर्कः न, तर्केषु इति उक्तं, तद् अनन्तरं वदिष्यामः। तर्केष्वपि असमश्रमस्य। अन्यच्च नैषधकाव्यं शृङ्गारामृतसीतगौ, शृङ्गारलक्षणस्य अमृतस्य चन्द्ररूपे इति उक्तं। न केवलं तत्, काश्मीरैर्महिते चतुर्दशतयीं विद्यां विदद्भिर्महाकाव्ये,
चतुर्दशतयीं विद्यां जानद्भिः सरस्वती जाग्रत अधिष्ठान काश्मीरदेशोद्भवैरपि विद्वद्भिः परीक्षापूर्वं पूजिते। काव्यमिदं काश्मीरदेशे तदानीन्तनकाले काश्मीर विदुषाम् आमोदः यदि भवति, सम्मोदः तत्र तैः प्रमाणं यदि क्रियते, प्रमाणीक्रियते चेदेव सर्वैः तत्र स्वीकार्यं भवति तन्महाकाव्यमिति। तेषु दिनेषु ये विद्वांसः इच्छन्ति स्वकीयग्रन्थस्य प्राशस्त्यं प्रचारप्रसारादिकं काश्मीरदेशीयैः विद्वद्भिः तत्र अनुमोदनं प्राप्तव्यं, तेषाम् अनुमोदनं प्राप्तव्यं। तथा तैः प्रशंसापूर्वकं परीक्षापूर्वकं पूजितम् इदं काव्यम् इति सः वदति। अयं मम्मटस्य भागिनेयः इति प्रसिद्धिर्वर्तते। अन्य अक्षुण्णरसप्रमेयभणितौ मम काव्ये इति स्वकीयस्य काव्यस्य एषः प्रशंसां करोति। एतत् सर्वं किमर्थम् अस्माभिः उक्तम् इत्युक्ते, एकेन एषः स्वयमेव स्वकाव्यस्य स्वरूपम् अस्माकं कृते प्रदत्तवान्। भवतु इदानीम् अस्य काव्ये अत्र किञ्चिदिव वयं पश्यामः। तत्र अयं तु शास्त्रकविर्वर्तते, न केवलं तत्र कविः, शास्त्रकविर्नाम कः इत्याद्यपि उच्यते। किञ्चिदिव अस्य साहित्यविषये, अस्य महाकाव्यस्थ श्लोकानां तत्र पठनपूर्वकं तद्विचारयामः। अधीतिबोधाचरणप्रचारणैः दशाश्चतस्रः प्रणयन्नुपाधिभिः चतुर्दशत्वं कृतवान् कुतः स्वयं न वेद्मि विद्यासु चतुर्दशस्वयं। नलमयं वर्णयति। अयं महाकविः प्रथमसर्गे श्रीहर्षः नलं स्वकाव्यनेतारं वर्णयति। सः नलः तत्र विद्याः चतुर्दश वर्तन्ते। अङ्गानि षडङ्गानि, वेदाश्चत्वारः दश, मीमांसा, न्यायविस्तरः, धर्मशास्त्रं, पुराणञ्च, विद्याह्येताः चतुर्दश इति तत्र मनुना उक्तं। तत्र चतुर्दश विद्याः सन्ति। अयं नलः किं कृतवान्? आत्मना अधीति बोध आचरण प्रचारणैः। अधीतिः नाम अध्ययनं, बोधः नाम अर्थज्ञानम्, आचरणं नाम अनुष्ठानं कर्मानुष्ठानं, प्रचारणं नाम अध्यापनम्। अध्यापनम् अनेन क्रियते वा? अयं राजा वर्तते, अतः धनादिर्दत्त्वा ब्राह्मणद्वारा वा अन्यद्वारा वा तत्र अध्यापनमपि कारितम्। एतैः चतुर्भिः प्रकारैः चतस्रः दशाः कुर्वन्, चतस्रः दशाः अधीतिबोध आचरणप्रचारणैः चतस्रः दशाः प्रणयन् उपाधिभिः प्रकारैः चतुर्दशत्वं कृतवान् कुतः स्वयं। चतुर्दशत्वं कृतवान् कुतः? चतुर्दश विद्याः इति वर्तते, पुनः दशाः चतस्रः प्रणयन् चतुर्दशत्वं कृतवान्। अतः न वेद्मि, विद्यासु चतुर्दशत्वे सिद्धे अपि अयं चतस्रः दशाः कृतवान्, केन हेतुना कृतवान् इति न जाने इति चमत्काररूपेण वदति। एवञ्च तथा तदोजसः अनेन श्लोकेन किं ज्ञायते अस्माभिः? सर्वैः अध्ययनशीलैः, न केवलम् अध्ययनम्, अस्माभिः सर्वैः तत्र ज्ञानार्थिभिः जिज्ञासुभिः किं कर्तव्यम्? एतत् चतुष्टयम् अस्माभिः, प्रकारचतुष्टयम् अस्माभिः स्वीकर्तव्यम्। अधीतिबोध आचरण प्रचारण, एतत् चतुष्टयं स्वीकर्तव्यमिति अयमेव पन्थाः समीचीनः पन्थाः इति अयं कविः अस्मान् बोधयति। अनन्तरं नलविषये तत्र वर्णयन् तदोजसस्तद्यशसस्थिता विमौ वृथेति चित्ते कुरुते यदा यदा तनोति भानोः परिवेशकैतवात् तथा विधिः कुण्डलनां विधोरपि। विधिः ब्रह्मा नलस्य तेजः, नलस्य यशः,
दृष्ट्वा तेजो यशोभ्यामेव सूर्यचन्द्राभ्यां यत् करणीयं तत् नलतेज यशोभ्यामेव क्रियते। तदोजसः तद्यशसः स्थितौ इमौ वृथा, इमौ सूर्यचन्द्रौ वृथा इति यदा यदा चित्ते गुरुते तनोति भानोः विधोरपि कुण्डलनां विधिः। तदानीम् अयं वृथा व्यर्थ वृथा भानुः वृथा विधिः वृथा इति एवं कुण्डलनं करोति। वृथा लिखितग्रन्थस्य कुण्डलनया लोपः यथा क्रियते तथा विधिः ब्रह्मा सूर्यचन्द्राभ्यां यत् करणीयं तत् नलतेजो यशोभ्यामेव क्रियते इति तयोः कुण्डलनं करोति इति तथा अतः सूर्यचन्द्रौ तत्र मण्डलरूपेण तत्र वर्तुलरूपेण स्तः इति वदति। अन्यच्च नलः कीदृशः, नलस्य वैभवं कीदृशं महात्म्यं कीदृशम् इत्युक्ते अयं दरिद्रो भवितेति वैधसीं लिपिं ललाटेऽर्थिजनस्य जागृतीं। नलः नलसमीपे यः आगच्छति अर्थिजनः तस्य ललाटे वैधसी लिपिं, वैधसी लिपिर्वर्तते, वैधसी लिपिः तत्र वर्तते, नाम ब्रह्मणा लिखिता, तत्र ललाटलिखिता भवति खलु, ब्रह्मणा लिखिता, तत्र अयं दरिद्रो भविता इति तत्र लिखिता वर्तते। अयं नलः किं कृतवान्, मृषा न चक्रे, एषः तत् मृषा कर्तुं तत्र ब्रह्मणः अवमानं तत्र अपमानः इति कृत्वा तथा न करणीयम् इति मृषा न चक्रे परं किं कृतवान्, प्रणीय दारिद्र्यदरिद्रतां नलः, दारिद्र्यदरिद्रो भव इति, दरिद्रो भव दरिद्रो अयं दरिद्रो भविता इत्यत्र दारिद्र्यदरिद्रो भविता इति दारिद्र्य इति तत्र लिखितवान्। एषः अल्पितकल्पपादपः, कल्पपादपं कल्पवृक्षमपि अल्पीकृतवान्। तादृशः दाता वर्तते, वदान्यः वर्तते नलः इति। ब्रह्मणः या लिपिर्वर्तते ललाटलिखिता तां ब्रह्मविषये गौरवात् तत् अपरिमृष्ट्वा मृज्य तत्र पूर्वं दारिद्र्य इति अनेन लिखितं, नाम ब्रह्म लेखनादपि अस्य लेखनं वर्तते इति। अन्यच्च तत्र नलः तत्र नलः नलनृपः तस्य केशपाशः एवं द्विधा विभक्तः वर्तते। किमर्थम् इत्युक्ते सः सर्वदा पीडाम् अनुभवति नलः। विभज्य मेरुः न यदर्थिसात्कृतो न सिन्धुरुत्सर्गजलव्ययैर्मरुः। मेरुपर्वतः यद्वर्तते तत् विभज्य नाम खण्डशः कृत्वा अर्थिनां याचकानां कृते न दत्तम् इति एवं कृतवान्। सिन्धुः यद्वर्तते लवणसमुद्रः तत् शुद्धीकृत्य मरुभूमौ तत्र न प्रसारितः इति वेदनाम् अनुभवन् एवं अन्यत् पार्श्वं कृतवान्। अमानी तत्तेन निजायशो युगम्, एतद्वयं मम अयशस्य कारणम् इति भावयित्वा द्विफालबद्धाः चिकुराः शिरस्थितं चिकुराः द्विफालबद्धाः एवं तत्र भागद्वये रूपेण कृतम् इति वदति। एतादृशं तत्र चमत्कारपूर्वकं तत्र अन्यैः यन्न उत्प्रेक्षितं तथा एषः श्रीहर्षः अस्माकं कृते ददाति। हृतसारमिवेन्दुमण्डलं दमयन्ती वदनाय वेधसा कृतमध्यबिलं विलोक्यते धृतगम्भीरखनीखनीलिमा। कथम् उत्प्रेक्ष्यते? दमयन्ती वदनाय, दमयन्ती वदननिर्माणवेलायां वेधसा ब्रह्मणा किं कृतम्, इन्दुमण्डले यत् सारमस्ति तत्र सर्वस्वभूतं तत् हृतं,
अपहृतं स्वीकृतं हृतसारमिव इन्दुमण्डलं दमयन्ती वदनाय वेधसा तदा यदा ब्रह्मणा सर्वं सारं तत्र चन्द्रबिम्बात् स्वीकृतं तत्र मध्ये बिलं जातं कृतमध्यबिलं विलोक्यते तत्र गहनं वर्तते बिलं तत्र बिले नाम इदानीम् अस्माभिः कलङ्कः दृश्यते खलु तत्र कलङ्कः न तत्र बिलं वर्तते बिलात् तत्र परभागे स्थितस्य आकाशस्य नीलिमा या वर्तते सा नीलिमा अत्र आगत्य तदेव दृश्यते तत्र कलङ्करूपेण अन्यत् किमपि नास्ति धृतगम्भीरखनी खनीलिमा कृतमध्यबिलं विलोक्यते धृतगम्भीरखनी खनीलिमा खनीलिमा धृतगम्भीरखनी गम्भीरखनी खनी खनिः नाम आकरः खनिः खनिः इति गोदावरी खनी इत्यादि उच्यते खलु खनिः तत्र विलोक्यते एवं तत्र एवं रूपेण एषः अस्माकं कृते तत्र नलविषये असमानरूपेण स्वप्रतिभया सम्यक् वर्णितवान् अन्यच्च एषः तत्र एकवारं दमयन्ती विषये वक्तुं नारदः इन्द्रं प्राप्तवान् देवलोकाधीशं स्वर्गलोकप्रभुम् इन्द्रं प्राप्तवान् तत्र तयोर्मध्ये संवादः जातः तत् संवादवेलायाम् इन्द्रः नारदेन सह दानस्य प्राशस्त्यम् एवं वदति कथं केवलं एतादृश तत्र काठिन्यमेव सर्वत्र न भवति अतीव ललितया सुकुमारया भङ्ग्या अपि महाकविरयं सम्यक् वदति तदर्थम् अयं श्लोकः उदाहरणं भवितुमर्हति शृण्वन्तु पूर्वपुण्यविभवव्ययलब्धाः सम्पदः अस्माभिः सम्पदः लब्धाः यदि लब्धाः कथं लब्धाः पूर्वपुण्यविभवव्यय पूर्वजन्मसु यत् पुण्यमस्माभिः आचरितं तस्य विभव तद्विभव माहात्म्यमस्ति खलु बहु पुण्यमाचरितं स्यात् तत्र पुण्यस्य विनिमयेन अथवा विनियोगेन व्ययेन इदानीं सम्पदः लब्धाः नाम अस्माकं पुण्यं व्ययीभूतम् इदानीं पुण्यं लुप्तम् प्राग्जन्मसु पूर्वजन्मसु यदस्माभिः आचरितं पुण्यं तत् लुप्तं तत् पुण्यलोपेनैव इदानीम् अस्माभिः सम्पदः प्राप्ताः तर्हि सम्पदः वा इदानीम् अस्माभिः सम्पदः प्राप्ताः वा अन्यथा किं प्राप्ताः विपदयेव विमृष्टाः यदि विचारिताः अस्माभिः सम्यक् विचारिताश्चेत् सम्पदः विपदयेव न सम्पदः कुतः तदानीं किं कर्तव्यं तर्हि इदानीम् अस्माभिः सम्पदः प्राप्ताः इति वयं भावयामः परं शास्त्ररीत्या सम्पदः न विपदः विपत्सु अस्माभिः किं कर्तव्यं शान्तिविधिः आचरितव्या विधिदृष्टः विधिना वेदेन उक्तः शान्तिविधिः यद्भवति तत् अस्माभिः आचरणीयः शान्तिकविधिः किं तत्र आचरणीया शान्तिकविधिः पात्रपाणिकमलार्पणमासां पात्र नाम योग्यस्य पाणिकमले अर्पणं यदि वयं सम्पन्नाः तत्सम्पदानां तासां सम्पदानां सार्थक्यं कथं भवति शास्त्रदृष्ट्या विपदः इति कृत्वा विपत्सु अस्माभिः विपन्निवारणाय शान्तिकविधिः यथा आचर्यते तथा इदानीं विपत्सु वयं स्मः नाम सम्पत्सु स्मः इति भावयामः परं शास्त्रदृष्ट्या विपदः विपत्सु स्मः अतः विपत्काले अस्माभिः पात्रपाणिकमलार्पणं कर्तव्यं तासु शान्तिकविधिः विधिदृष्टः इति सम्यक् वदति किमर्थं दानं कर्तव्यम् अस्माभिः सम्पदः प्राप्ताः पूर्वपुण्यलोपेन पूर्वपुण्यव्ययेन इदानीं सम्पन्नाः वयं जाताः
अतः सम्पदः विपदः अस्मिन् समये विपत्सु अस्माभिः शान्तिकविधिः आचरणीया। तत् कथमाचरणीया? पात्रपाणिकमलार्पणेन आचरणीया इति सम्यक् बोधयति, ललितया भङ्ग्या बोधयति। एवञ्च इतोपि अनेन सम्यक् बहु विषयाणि तत्र उच्यन्ते। विशिष्य अस्माकं संस्कृतानुरागिणां, संस्कृत अध्येतॄणां, संस्कृतज्ञानाञ्च अत्यन्तम् इष्टतमं विषयम् एषः स्वनैषधे निबध्नाति। तत्र बबन्ध किं वदति संस्कृतभाषाविषये? तत्र दमयन्ती स्वयंवरसभागारे दिग्भ्यः नानादिग्भ्यः समागताः बहवः राजानः प्रमुखाः बहवः समागताः वर्तन्ते। साक्षात् दिक्पालाः अपि इन्द्र, अग्नि, वरुण, यम, कुबेरादयः तादृशाः अपि तत्र आगताः। किमर्थम् आगताः? सर्वेषां हृदये किं वर्तते? दमयन्तीं स्वकीयां कर्तुं ते सर्वे वाञ्छन्ति। परं सर्वे आगताः स्वयंवरसभायाम् उपविष्टाः। सापि प्रवेक्ष्यति। एते सर्वे तत्र उपविश्य परस्परं भाषन्ते। कया भाषया भाषन्ते? एतेषां सर्वेषां भाषा का इति विषये श्रीहर्षः अस्माकं वदति। अन्योन्यभाषानवबोधभीतेः, अन्यभाषा अनवबोधभीतेः। अस्य भाषा अन्य, तस्य भाषा अन्य, अन्योन्यभाषा अनवबोधभीतिः वर्तते। कथं मम भाषां स जानाति, अतः केन प्रकारेण अहं कया भाषया तेन सह व्याहर्तुं शक्तः इति भीतिर्वर्तते। तां भीतिं विहाय सर्वे एकां भाषाम् आश्रित्य सम्यक् व्यवहारम् अकुर्वन्। का भाषा सा? संस्कृत्रिमाभिः व्यवहारवत्सु। ते व्यवहारं कुर्वन्ति, वाग्भिः व्यवहारं कुर्वन्ति। कीदृशीभिः वाग्भिः? संस्कृत्रिमाभिः व्यवहारवत्सु दिभ्यः समेतेषु नरेषु। वाग्भिः दिग्भ्यः समेतेषु सम्यक् एतेषु आगतेषु नरेषु अन्योन्यभाषा अनवबोधभीतेः व्यवहारवत्सु संस्कृत्रिमाभिः वाग्भिः व्यवहारवत्सु सौवर्गवर्गो न जनैरचिह्नी। इदानीं किं जातं? सर्वे ये समागताः नानादिग्भ्यः दमयन्ती स्वयंवरसभागारे स्थिताः उपविष्टाः, तेषां मध्ये व्यवहारः प्रचलति। व्यवहारः संस्कृत्रिमाभिः वाग्भिः प्रचलति। किमर्थम्? अन्योन्यभाषा अनवबोधभीतेः। तदानीं किं जातं? जनैः सौवर्गवर्गः देववर्गः न चिह्नि, न अचिह्नि। तैः के देवाः, के मनुष्याः? एतेषु मध्ये देवाः के, मनुष्याः के? यतोहि देवानां भाषा संस्कृतं, मनुष्याणामपि भाषा इदानीं सर्वदिग्भ्यः आगतानामपि भाषा संस्कृतम्। इदानीं देवमनुष्ययोर्मध्ये भेदः ज्ञातुं ते न शक्ताः इति वदति। अनेन किं ज्ञायते? भारते तस्य काले का भाषा वर्तते? सर्वेषां तत्र ये जानन्ति अक्षरम् अथवा अक्षरं जानन्ति वा न वा, तस्मिन् काले मौखिकम् एव सर्वम् आसीत्। लेखनम् आसीत् वा न वा इति न जानीमः। कुत्रचित् केचन लिखन्ति स्म, सर्वे न लिखन्ति, परन्तु सर्वैः व्यवह्रियते एका भाषा। परस्परं तत्र
अवबोधार्थं या भाषा स्वीकृता सा संस्कृतमासीत्। विश्वतः सर्वे दिग्भ्यः समेतेषु नरेषु समस्तदिग्भ्यः नानादिग्भ्यः समागतानां व्यवहारभाषा संस्कृतमासीदिति अनेन लिखितम्। इदानीम् अस्माभिः संस्कृतभाषा व्यवहारभाषा कर्तव्या। अस्माभिः सर्वैः संस्कृते व्यवहारः करणीयः। संस्कृतभाषायां व्यवहारः अस्माभिः क्रियते चेदेव वयं भारतीयाः इति यत् उद्घोष्यते तत्तु अनेन स्पष्टम् उल्लिखितमस्ति अत्र। अतः सर्वैः संस्कृतानुरागिभिः एषः श्लोकः कण्ठस्थीकरणीयः इति मम विज्ञापनं। तत्र पुनरेकं वारं पठामि। अन्योन्यभाषानवबोधभीतेः संस्कृत्रिमाभिः व्यवहारवत्सु दिग्भ्यः समेतेषु नरेषु वाग्भिः सौवर्गवर्गो न जनैः अचिह्नी। दशमसर्गे दशमसर्गे वर्तते अयं श्लोकः। 34 श्लोकः 34। अतः एषः श्लोकः संस्कृतानुरागिभिः सर्वैरपि स्वीकरणीयः इति अहं विज्ञापयामि। अन्यच्च एकवारं किं ज्ञातं, स्वयंवरात् पूर्वं तत्र इन्द्रस्य देवनाथस्य देवराजस्य इन्द्रस्य दूतिकाः चतस्रः आगत्य दमयन्तीम् उद्दिश्य इन्द्रं वृणीष्व इन्द्रः तादृशः महान् देवाधिदेवः स्वर्गलोकैकनायकः तां वृणीष्व सः मन्मथः एवं बहु तस्याः समीपे उक्तवत्यः। तदानीं एषा वदति तत्र स्वर्गं भवति अनेन शरीरेणैव स्वर्गं प्राप्तुं स्वर्गं प्रवेष्टुम् अर्हति। तदा यदि इन्द्रेण सह पाणिग्रहणं भवति इत्यादि बहु वदत्यः आसन्। तदानीम् एषा वदति किमर्थं स्वर्गम्, अहं भारते अस्मि। वर्षेषु यद्भारतमार्यधुर्याः स्तुवन्ति। आर्यधुर्याः ये पूज्यतमाः भवन्ति ते वर्षेषु नाम देशेषु भारतं स्तुवन्ति, भारतदेशं स्तुवन्ति। वर्षेषु यद्भारतमार्यधुर्याः स्तुवन्ति गार्हस्थ्यमिवाश्रमेषु। आश्रमेषु गार्हस्थ्यं यथा स्तुवन्ति प्राज्ञाः, गार्हस्थ्यं नाम गृहस्थाश्रमं, तथा वर्षेषु समस्तदेशेषु भारतम् आर्यधुर्याः स्तुवन्ति। तत्रास्मि पत्युः वरिवस्य येह शर्मोर्मिकिर्मीरितधर्मलिप्सुः। अहं तत्र अस्मि, तत्र भारते अस्मि, अत्रैव अहं पत्युः सेवाम् आचरिष्ये। तेन किं भविष्यति मम शर्म सुखं, शर्मोर्मि सुख ऊर्मयः नाम तत्र शर्मोर्मि मिश्रित नाम सुखमिश्रित धर्माचरणमपि वर्तते। अत्र भारतदेशे अहं पतिसेवां कुर्वन्ती सुखं प्राप्स्यामि, तथा तेन सह गृहिणी धर्मे स्थितत्वात् धर्ममपि आचरिष्ये। अतः धर्माचरणं सुखप्राप्तिः च अत्र वर्तते। स्वर्गे किमस्ति, स्वर्गे सतां शर्म, स्वर्गे सतां ये अत्र यागादि अनुष्ठातारः ये भवन्ति तेषां स्वर्गकामो यजेत इति श्रुत्या ये यागादिकं कृतवन्तः तेषां कृते स्वर्गं भविष्यति, स्वर्गं गमिष्यन्ति। तत्र किं शर्म भवति तेषां, परं न धर्माः, तत्र धर्माचरणं नास्ति। भवन्ति भूमौ इह तच्च ते च, इह भूमौ तत् सुखं शर्म वर्तते, ते च धर्माः अपि वर्तन्ते। शक्यामखेनापि मुदोमराणाम्, अत्र अस्माभिः यागाद्याचरणेन अमराणां देवानां मुदः सन्तोषः अपि अस्माभिः कर्तुं शक्यते। तत्र स्थित्वा देवतानां सन्तोषकरणं तत् नापेक्षते। अत्रैव स्थित्वा यागाद्याचरणेन देवानां मुदः अपि अस्माभिः प्राप्तुं
शक्यते सम्पादयितुं शक्यते कथं विहाय त्रयम् एकमीहे भारते यदि अस्मि अत्र त्रयमस्ति शर्म वर्तते धर्माः एवं देवानां मुदः अपि वर्तते त्रयं विहाय एकं केवलं शर्म तदर्थं किमर्थं मया स्वर्गमागन्तव्यम् इति वदति एवं भारतराष्ट्रस्य प्रशंसा अपि श्रीहर्षेण एवं तत्र स्वनायिकायाः मुखतः कण्ठतः एतत् सर्वम् अस्माकं कृते तेन बोधितम् एवञ्च इदानीम् अस्माभिः शास्त्रकविः इत्युच्यते खलु नैषधकाव्यस्य विषये अन्यत् सर्वं साहित्यमर्मज्ञैः उच्यते परन्तु नैषधकाव्यपठनार्थम् अस्माभिः तत्तत् शास्त्रपरिचयः अपेक्षते शास्त्राणां प्राथमिक न केवलं प्राथमिकं क्षुण्णं ज्ञानम् अपेक्षते यदि क्षुण्णं ज्ञानं नास्ति सामान्यतयापि शास्त्रविषये अस्माकं यदि ज्ञानं नास्ति तर्हि नैषधश्लोकानां तत्र बोधः न भवति अर्थज्ञानम् अस्माभिः सम्पादयितुं न शक्यते अतः नैषधं विद्वदौषधम् इति तदर्थम् उक्तवन्तः एकं श्लोकं वदामि तत्र एकस्य श्लोकस्य कृते अस्माभिः किं किं ज्ञातव्यं तेन किं किं मनसि निधाय तत्र श्लोकरचना कृता इति अस्माभिः द्रष्टुं शक्यते तत्र दमयन्तीं परिणेतुं देवाः अपि उत्सुकाः विशिष्य इन्द्र यम वरुण कुबेराः तत्र चत्वारः एवं नलः परन्तु दमयन्त्याः मनसि नलः वर्तते दमयन्त्याः मनसि नलः वर्तते इति ते देवाः चत्वारः अपि नलरूपं धृत्वा यथा नलः तथा ते नलरूपं गृहीत्वा तस्याः स्वयंवरसभां गतवन्तः तदानीं सा कथं ज्ञातवती तत्र पञ्चनलाः सन्ति पञ्चनलेषु कमपि सा कस्य विषयेपि तस्याः श्रद्धा न भवति यतोहि एषः निजनलो वा अथवा एषः निजनलो न वा कथं ज्ञातुं शक्यते एषः सत्यनलो वा असत्यनलो वा इति तत्र कथं लिखति कविः इति पश्यामः अयं शास्त्रकविः इति मया उक्तं शास्त्रकविः इत्युक्ते किं शास्त्रकवेः लक्षणं किं भवति प्रथयन्नर्थम् अर्थं प्रथयन् लीनं समभिप्लुतं स्फुटीकुर्वन् लीनं समभिप्लुतं स्फुटीकुर्वन् लीनं समभिप्लुतम् अर्थं लीनं अर्थं प्रथयन् समभिप्लुतं स्फुटीकुर्वन् अल्पमनल्पं रचयन् अल्पम् अनल्पं रचयन् पूर्वम् अस्माभिः उक्तं केवलं तत्र महाभारतात् नलदमयन्त्योः अनुरागः विवाहः तावत्पर्यन्तमेव स्वीकृत्य समग्रं नलचरित्रं न गृहीत्वा केवलं तावत्पर्यन्तं गृहीत्वा अनेन महान् कायः तत्र नैषधाख्यः ग्रन्थः लिखितः इति भवति प्रथयन्नर्थं लीनं समभिप्लुतं स्फुटीकुर्वन् अल्पमनल्पं रचयन् अनल्पम् अल्पञ्च शास्त्रकविः शास्त्रकविः एतादृशः भवति अल्पम् अनल्पं रचयति अनल्पम् अल्पञ्च रचयति अर्थं प्रथयन् तत्र लीनम् अर्थं प्रथयन् समभिप्लुतं स्फुटीकुर्वन् एवं सः तादृशः एव शास्त्रकविः भवति इदानीं तस्य शास्त्रकविः इति अस्माभिः उच्यते कथं वा सः शास्त्रम् एकस्मिन् सर्वत्र समग्रे तस्य ग्रन्थे यत्र यत्र पश्यामः तत्र तत्र सर्वशास्त्रस्यापि विषयः भवति एकस्मिन् श्लोके योगशास्त्रस्य विषयः एकस्मिन् श्लोके न्यायशास्त्रविषयः एकस्मिन् श्लोके तत्र बौद्धविषयः तर्कविषयः वैशेषिकविषयः एवं एवं साङ्ख्यविषयः अद्वैतविषयः विशिष्य अयम् अद्वैती वर्तते अतः
एषः कथं तत्र उक्तवान् इति एकमेव श्लोकम् उक्त्वा अहं तद्विषये तस्य शास्त्रकवि स्थितिम् अहं प्रदर्शयितुम् इच्छामि। साप्तुं प्रयच्छति पक्षचतुष्टयेतां तल्लाभशंसिनि न पञ्चमकोटिमात्रे श्रद्धां दधे निषधराड्विमतौ मतानाम् अद्वैततत्त्वैव सत्यतरेऽपि लोकः। अत्र मतानां बाहुल्यं वर्तते, मतानाम् ऐकमत्यं नास्ति। मतानां विमतौ सत्यतरे अद्वैततत्त्वे लोकः न श्रद्धां दधे। यथा श्रद्धां न दधे अद्वैतं वेदप्रतिपाद्यं तत्त्वं वेदेन प्रतिपाद्यते। तस्मिन्नपि सत्यतरम् इति यदा वेदः बोधयति तात्पर्यवती श्रुतिः मातृसदृशा ततोपि अधिका श्रुतिः बोधयति अस्मान् अद्वैतमेव सत्यम् एकमेवाद्वितीयं नेह नानास्ति किञ्चन इत्यादि श्रुतयः तत्र सन्ति। श्रुतीनां तत्र ज्ञानात् अस्माभिः ज्ञायते सत्यतरं अद्वैतमेव इति। सत्यतरेपि अद्वैततत्त्वे लोकः जनः यथा श्रद्धां न करोति। कुतः? तत्र मतबाहुल्यात् तत्र ऐक्यं नास्ति इति कृत्वा एषः साङ्ख्यः एकं विषयं वदति, अन्यः नैयायिकः अन्यं विषयं वदति, बौद्धः अपरं विषयं वदति, जैनः अन्यद्विषयं वदति। अतः तत्र तेषां तत्र संशयः वर्तते, किं सत्यं किम् असत्यमिति। सत्यतरम् अद्वैतमिति यद्यपि ज्ञायते, परन्तु तत्र लोकः न श्रद्धां करोति। तथा एषा पक्षचतुष्टये साप्तुं प्रयच्छति पक्षचतुष्टयेतां तल्लाभशंसि निन्न पञ्चमकोटिमात्रे। पक्षचतुष्टयम् अत्र किं? पक्षचतुष्टयं देवचतुष्टयम्। अत्र साङ्ख्य न्याय बौद्ध जैन पक्षचतुष्टयम्। साङ्ख्यैः किमुच्यते? साङ्ख्यैः किमुच्यते? सर्वैः अस्माभिः किञ्चित् श्रद्धावद्भिः ज्ञातव्यं। साङ्ख्यैः प्रतिशरीरं भिन्नान् शुद्धज्ञानस्वभावान् बहून् आत्मनः साङ्ख्याः इच्छन्ति। साङ्ख्याः किम् इच्छन्ति? प्रतिशरीरं भिन्नान् शुद्धज्ञानस्वभावान् बहून् आत्मनः आत्मबाहुल्यम् इच्छन्ति। प्रतिशरीरं भिन्न शुद्धज्ञानस्वभाव आत्मबाहुल्यं। नैयायिकाः तत्र वैशेषिकानामपि निवेशो भवतु। यत्र साङ्ख्यानां तत्र धर्म योगप्रतिपादकानामपि तत्र निवेशो भवतु। इदानीं नैयायिकाः किं कुर्वन्ति? प्रतिशरीरं भिन्नान् सर्वव्यापकान् ज्ञानादिनवविशेषगुणवतः आत्मनः इच्छन्ति। नाम अत्रापि आत्मबाहुल्यं वर्तते, आत्मबहुत्वं। तत्र जैनाः किं वदन्ति? प्रतिशरीरं भिन्नान् देहपरिमाणान् सङ्कोचविकासशीलान् बहून् आत्मनः अङ्गीकुर्वन्ति। तैरपि आत्मबाहुल्यं। बौद्धाः प्रतिदेहं भिन्नान् क्षणिकज्ञानसन्ततिरूपान् बहूनेव आत्मनः इच्छन्ति। एवं पक्षचतुष्टयं वर्तते। सर्वैरपि एतैः पक्षचतुष्टयवादिभिः किं क्रियते? आत्मनो बहुत्वम्। आत्मनः तत्र बहवः आत्मानः सन्ति। एकम् एव आत्मा पदार्थः सत्यपदार्थः इति ते न वदन्ति। वेदेन किमुच्यते? एकमेवाद्वितीयम्। आत्मातिरिक्तः वस्तु नास्ति। आत्मातिरिक्तः अन्यः वस्तु नास्ति। आत्मा एक एव सत्यपदार्थः। परम् एतैः प्रौढ
युक्तिमद्भिः एतैः युक्तिसहस्रैः एतेन तत्सर्वं प्रतिपाद्यते। तत्सर्वं दृष्ट्वा तत्सर्वं श्रुत्वा अस्माभिः सत्यं खलु एवं सम्यक् प्रतिपाद्यते एतैः इति अस्माभिः चिन्त्यते। तथा एते प्रतिपादयन्ति। सा दमयन्ती निषधराड्विमतौ इदानीम् अत्र पञ्चनलाः सन्ति। निषधराड्विमतौ नाम निषधराड् नलस्य विमतौ सन्देहे पञ्चमकोटिमात्रे सः पञ्चमकोटिमात्रे सत्यतरे अपि सः एव सत्यतरः श्रद्धां न दते तस्मिन्नपि श्रद्धां सा न कृतवती। यदि सः इन्द्रः स्यात् अहं किं कुर्याम्? एवं प्रत्येकस्य समीपं गत्वा सः पञ्चमस्थाने वर्तते, परन्तु तस्य विषयेपि श्रद्धां न करोति सा। तल्लाभशंसिनी एषा मामेव उरुणुते, अवश्यं मां मम कंठे पुष्पं वरमालां प्रयच्छति इति एते देवाः आशंसन्ते। तल्लाभशंसिनी पक्षचतुष्टये तां श्रद्धाम् आप्तुं न प्रयच्छति सति भैमीप्राप्त्यभिलाषेण अतिसुन्दररूपधारणात् कृत्रिमरत्नादिष्विव मायानलेषु बहुरूपातिशयदर्शनात् मायानलेषु बहुरूप अतिशयदर्शनमपि भवति। एते अतीव सुन्दरतया दृश्यन्ते मायानलाः। तेषु नलनिश्चयं प्रतिषेधति सति एषः नलः न, एषः न, एषः न एवं प्रतिषेधं करोति, परन्तु सत्यतरे पञ्चमकोटिमात्रेपि श्रद्धां न लेभे इति वदति। नाम इदानीम् अस्माभिः किं ज्ञातव्यम्? अस्मिन् श्लोके अर्थावबोधाय अस्माभिः अन्येषां दर्शनानां तत्र सिद्धान्तः कः इति अस्माभिः ज्ञातव्यमस्ति। अन्यथा तादृशज्ञानं विना एतादृशस्थले अस्माभिः तत्र अवगतिः लब्धुं न शक्यते। अतः तत्र कनिष्ठरूपेण तत्र अल्पाल्परूपेण तत्र अस्माभिः समस्तशास्त्राणां तत्र मौलिकं स्वरूपं किम् इति ज्ञातव्यम्। अन्यथा नैषधस्य तत्र परिचयः दुरवबोधत्वात्, यतोहि सः महान् दार्शनिकः वर्तते। समस्तशास्त्राणामपि तत्र तन्निवेशे श्लोके काव्ये तत्र तदर्थनिवेशने महान् पटुः वर्तते, समर्थः वर्तते। अतः सामान्यज्ञानं, शास्त्राणां सामान्यज्ञानम् अपेक्षते। एवं अहं निवेद्य किञ्चिदिव तद्विषये उक्त्वा अहम् एतत् प्रसङ्गं समापयिष्यामि। तत्र महाभारते एकः विषयः वर्तते। दमयन्तीं कलिः अपि आप्तुम् इच्छति, परन्तु सः न प्राप्तवान्। अतः तस्य नले द्वेषः। कथञ्चित् अहं तत्र तस्य पराजयम् अहं साधयिष्यामि इति सः चिन्तितवान्। सः अवकाशकृते सः सर्वदा तत्र कृतक्षणः आसीत्। एकवारं किम् अभवत्? कृत्वा मूत्रमुपस्पृश्य सन्ध्यामास्ते स नैषधः। मूत्रं कृत्वा उपस्पृश्य नाम आचम्य, अकृत्वा पादयोः शौचं, पादशौचम् अकृत्वा नैषधः नलः सन्ध्यामास्ते, सन्ध्यावन्दनं कृतवान्। तस्मिन् समये एषः इदानीम् अशुचिः इति झटिति तत्रैनं कलिराविशत्। तदानीं कलिः तं प्रविष्टवान्। अशुचि यदा वयम् अशुचि भवामः तदा किं भविष्यति? इदानीं करोना इत्युच्यते। कोरोना समये किं वदन्ति सर्वे? शौचं निरन्तरम् अस्माभिः शुचिभिः भाव्यम्, अन्यथा कोरोना इति वदन्ति। एवं कलिः सः यदा अशुचिः आसीत् तस्मिन् क्षणे कलिः प्रविष्टः। अन्ततो गत्वा
महाभारते वर्तते कर्कोटकस्य नागस्य दमयन्त्या नलस्य च ऋतुपर्णस्य राजर्षेः कीर्तनं कलिनाशनमिति नलचरित्रे यानि पात्राणि सन्ति तत्र तेषां सर्वेषामपि अतीव उत्कृष्टस्थितिर्वर्तते। अतः तेषां स्मरणेन अस्माकं तेषां कीर्तनेन कलिनाशनं भवति, कलिदोषः अस्माकं दूरीभवति इति तत्र वर्तते। अतः अतीव परमपवित्र आधायकं विषयं स्वीकृत्य अयं महाकविः श्रीहर्षः तत्र काश्याम् अयमासीत्, कान्यकुब्जेश्वरात् तत्र ताम्बूलद्वयादि प्राप्तिः अनेन जाता। एषः तत्र खण्डनखण्डखाद्येपि तत्र उदयनाचार्यः इति अस्य पूर्वतनः नैयायिकः आसीत्। तेन स्वीयेषु ग्रन्थेषु यद्यद् विषयः उक्तः अनेन तत् खण्डयित्वा सः किं कृतवान्, अनिर्वचनीयख्यातिः इति अद्वैतवेदान्तिनां सिद्धान्तः तां स्थापितवान्। तत्र तेन वितण्डा इति स्वीकृतं। वितण्डा इत्युक्ते किम्, अन्यस्य दूषणमेव, स्वपक्षस्थापनविषये तस्य श्रद्धा न भवति। भवता यदुक्तं तत् असमीचीनं, तत् तुच्छम् इति वदति। तादृशीं सरणिम् अवलम्ब्य सः प्रौढवादं कृतवान्, सम्यक् तत् खण्डितवान्। अर्थात् तत् खण्डनात् स्वमतस्थापनमपि जातं। तादृशः महाकविः चिन्तामणिमन्त्रोपासकः, चिन्तामणिमन्त्रोपासनेन प्रतिभां लब्ध्वा काश्मीरदेशीयैः विद्वद्भिरपि महितं तत्र नैषधमहाकाव्यं प्रणीय अतीव उत्कृष्टतया, न केवलं तत् संस्कृतभाषायाः महत्त्वं, संस्कृतं सर्वेषां भाषा विश्वे ये वर्तन्ते सर्वेषामपि विश्ववासिनां तत्र लिङ्क् लैंग्वेज, तेषाम् अनुसन्धानभाषा इति प्रकटितं। भारतस्य वैशिष्ट्यमपि प्रकटितम्। एतत् सर्वमपि अनेन कृतम् इति कृत्वा अयं महाकविः श्रीहर्षः सर्वदा अस्माकं प्रातस्मरणीयः वर्तते। तादृशस्य नैषधकाव्यस्य विषये यत् तत्र बहु वक्तुं वर्तते, परन्तु यथा समयं यथामति तत्र निवेदितमिति विनीतः अहं विरमामि।